ॐ श्री गणेशाय नमः। देवैः कृतां महाविष्णुस्तोत्रम्। सूत उवाच। ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गत्स्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्या महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा मत्स्यावतारे वेदानामुद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपार दैत्यारी सुरकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयातिदैत्यनाशार्था मादिसूकररूपधृक् मह्यूधारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृत्ताङ्गं तस्मै नृहरै नमः। वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं छञ्छलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महीं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योषौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देवा कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच। प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहम्। वृणुध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मृतेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेत गृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा। न रोगा वातिका पैता क्लेश्मसम्भविनस्तथा। नाकालमरणं तस्य कदापि न भविष्यति। सन्तति चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्तिन दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तद् संशयम्। नाशयामि न सन्देहश्चात्र कार्योर्णरेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरूचुर्वृषाकपे। सूत उवाच। ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गत्स्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वज। दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णो ध्रुवेशाद्य जगत् उत्पत्तिकारणा। मत्स्यावतारे वेदानामुद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपार दैत्यारे सुरकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयातिदैत्यनाशार्था मादिसूकररूपधृक्। मह्यूद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वरदृप्ताङ्गं तस्मै नृहरै नमः। वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं छञ्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महीं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योषौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारस्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच। प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ। भवतां नाशयिष्यामि दुःखं परमदुःसहम्। वृणुध्वं च वरं मत्तो देवा परमदुर्लभम्। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेत गृहं सुरा। नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा। न रोगा वातिका पैता श्लेष्मसम्भविनस्तथा। नाकालमरणं तस्य कदापि न भविष्यति। सन्तति चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यैर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ती न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम्। नाशयामि न सन्देहश्चात्र कार्यो नरेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरूचुर्वृषाकपिम्। सूत उवाच। ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता। देवा ऊचुः। जय विष्णो रमेशाद्य महापुरुषपूर्वज। दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णो ध्रुवेशाद्य जगत् उत्पत्तिकारणा। मत्स्यावतारे वेदानामुद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपार दैत्यारे सुरकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयातिदैत्यनाशार्था मादिशूकररूपधृक्। मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वरदृप्ताङ्गं तस्मै नृहरै नमः। वामनं रूपमास्थाय त्रैलोक्याश्वरमोहितां। बलिं छञ्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे। रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे। श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः। भारक्रान्तां महीं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये। बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते। कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारस्ते देवा भक्तानां रक्षणाय वै। दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु। रूपं येन त्वया देवा कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः। उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ। भवतां नाशयिष्यामि दुःखं परमदुःसहम्। वृणुध्वं च वरं मत्तो देवा परमदुर्लभम्। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेत गृहं सुरा। नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा। न रोगा वातिका प्रेता श्लेष्मसम्भविनस्तथा। नाकालमरणं तस्य कदापि न भविष्यति। सन्तति चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यैर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ती न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम्। नाशयामि न सन्देहश्चात्र कार्यो नरेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरूचुर्वृषाकपे। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गत्स्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वज। दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णो ध्रुवेशाद्य जगत् उत्पत्तिकारणा। मत्स्यावतारे वेदानामुद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपार दैत्यारे सुरकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयातिदैत्यनाशार्था मादिसूकररूपधृक्। मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वरदृप्ताङ्गं तस्मै नृहरै नमः। वामनं रूपमास्थाय त्रैलोक्याश्वरमोहितां। बलिं छञ्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रुविनाशाय सहस्रकरशत्रवे। रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे। श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महीं योषा उञ्जुहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं ददौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारस्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ। भवतां नाशयिष्यामि दुःखं परमदुःसहम्। वृणुध्वं च वरं मत्तो देवा परमदुर्लभम्। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेत गृहं सुरा। नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा। न रोगा वातिका प्रेता क्लेश्मसम्भविनस्तथा। नाकालमरणं तस्य कदापि न भविष्यति। सन्तति चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यैर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ती न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम्। नाशयामि न सन्देहश्चात्र कार्यो नरेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरूचुर्वृषाकपिं। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गत्स्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वज। दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णो ध्रुवेशाद्य जगत् उत्पत्तिकारणा। मत्स्यावतारे वेदानामुद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपार दैत्यारे सुरकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयातिदैत्यनाशार्था मादिशूकररूपधृक्। मह्यूधारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वरदृप्ताङ्गं तस्मै नृहरै नमः। वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं छञ्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महीं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारस्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहम्। वृणुध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेत गृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिका पैता क्लेश्मसम्भविनस्तथा। नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ती न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्यो नरेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरूचुर्वृषाकपे। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गत्स्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्द महायज्ञस्वरूपक महाविष्णो ध्रुवेशाद्य जगत् उत्पत्तिकारण मत्स्यावतारे वेदानामुद्धाराधाररूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः। जया कूपार दैत्यारी सुरकार समर्पक अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयातिदैत्यनाशार्थ मादिसूकररूपधृक् मह्यूधारकृतोद्योग कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरै नमः। वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं छञ्छलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महीं योषा उञ्जुहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारस्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणुध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेत गृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिका पैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति। सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ती न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चेदस्ति। चात्र कार्योर्णरेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरुचुर्वृषाकपि।